ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 5 श्लोका 2। कालः कर्म कालः कर्म कालः कर्म कालः कर्म कालः कर्म कालः कर्म गुणाः च गुणाः च गुणाः च गुणाश्च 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 जीवनिवहाः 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 कालः कर्म गुणाश्च कालः कर्म गुणाश्च कालः कर्म गुणाश्च जीवनिवहाः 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 विश्वं च विश्वं च विश्वं च कार्यं विभो कार्यं विभो कार्यं विभो विश्वं च कार्यं विभो विश्वं च कार्यं विभो विश्वं च कार्यं विभो कालः कर्म गुणाश्च कालः कर्म गुणाश्च कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो जीवनिवहा विश्वं च कार्यं विभो जीवनिवहा विश्वं च कार्यं विभो कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चित् लीलारतिं चित् लीलारतिं चित् लीलारतिं चिल्लीलारतिं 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 एयुषि त्वयि एयुषि त्वयि एयुषि त्वयि चिल्लीलारतिं एयुषि त्वयि चिल्लीलारतिं एयुषि त्वयि चिल्लीलारतिं एयुषि त्वयि चिल्लीलारतिमेयुषि त्वयि चिल्लीलारतिमेयुषि त्वयि चिल्लीलारतिमेयुषि त्वयि तदा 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 निर्लीनतां निर्लीनतां निर्लीनताम् आययुः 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 निर्लीनतामाययुः निर्नीलतामाययुः निर्नीलतामाययुः चिल्लीलारतिमेयुषि त्वयि चिल्लीलारतिमेयुषि त्वयि चिल्लीलारतिमेयुषि त्वयि तदा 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 निर्लीनतामाययुः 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 चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां न एव वदन्ति तेषां न एव वदन्ति तेषां न एव वदन्ति तेषां नैव वदन्ति तेषां नैव वदन्ति तेषां नैव वदन्ति असत्वम् असत्वम्
असत्वम् अयि भोः अयि भोः अयि भोः तेषां नैव वदन्त्यसत्त्वमयि भोः तेषां नैव वदन्त्यसत्त्वमयि भोः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना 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 तिष्ठताम् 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 शक्त्यात्मना तिष्ठताम् शक्त्यात्मना तिष्ठताम् शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं नो चेत् किं नो चेत् किं गगनप्रसूनसदृशां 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 भूयः भवेत् सम्भवः भूयः भवेत् सम्भवः भूयः भवेत् सम्भवः भूयो भवेत् सम्भवः भूयो भवेत् सम्भवः भूयो भवेत् सम्भवः नो चेत् किं नो चेत् किं नो चेत् किं गगनप्रसूनसदृशां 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 भूयो भवेत् सम्भवः भूयो भवेत् सम्भवः भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः कालकर्मगुणाश्च जीवनविहा विश्वं च कार्यं विभो कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः
नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः। तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम्। नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः।